ॐ नारसिंहाय नमः। ॐ महासिंहाय नमः। ॐ दिव्यसिंहाय नमः। ॐ महाबलाय नमः। ॐ उग्रसिंहाय नमः। ॐ महादेवाय नमः। ॐ स्तम्भजाय नमः। ॐ उग्रलोचनाय नमः। ॐ रौद्राय नमः। ॐ सर्वाद्भुताय नमः। ॐ श्रीमते नमः। ॐ योगानन्दाय नमः। ॐ त्रिविक्रमाय नमः। ॐ हरये नमः। ॐ कोलाहलाय नमः। ॐ चक्रिणे नमः। ॐ विजयाय नमः। ॐ जयवर्धनाय नमः। ॐ पञ्चाननाय नमः। ॐ परस्मै ब्रह्मणे नमः। ॐ अघोराय नमः। ॐ घोरविक्रमाय नमः। ॐ ज्वलन्मुखाय नमः। ॐ ज्वालमालिने नमः। ॐ महाज्वालाय नमः। ॐ महाप्रभवे नमः। ॐ निटिलाक्षाय नमः। ॐ सहस्राक्षाय नमः। ॐ दुर्निरीक्ष्याय नमः। ॐ प्रतापनाय नमः। ॐ महादंष्ट्रायुधाय नमः। ॐ प्राज्ञाय नमः। ॐ चण्डकोपिने नमः। ॐ सदाशिवाय नमः। ॐ हिरण्यकशिपुध्वंसिने नमः। ॐ दैत्यदानवभञ्जनाय नमः। ॐ गुडभद्राय नमः। ॐ महाभद्राय नमः। ॐ बलभद्राय नमः। ॐ सुभद्रकाय नमः। ॐ करालाय नमः। ॐ विकरालाय नमः। ॐ विकर्त्रे नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ त्रिलोकात्मने नमः। ॐ ईशाय नमः। ॐ सर्वेश्वराय नमः। ॐ विभवे नमः। ॐ भैरवाडम्बराय नमः। ॐ दिव्याय नमः। ॐ अच्युताय नमः। ॐ कविमाधवाय नमः। ॐ अधोक्षजाय नमः। ॐ अक्षराय नमः। ॐ शर्वाय नमः। ॐ वनमालिने नमः। ॐ वरप्रदाय नमः। ॐ विश्वम्भराय नमः। ॐ अद्भुताय नमः। ॐ भव्याय नमः। ॐ श्रीविष्णवे नमः। ॐ पुरुषोत्तमाय नमः। ॐ अनघास्राय नमः। ॐ नखास्राय नमः। ॐ सूर्यज्योतिषे नमः। ॐ सुरेश्वराय नमः। ॐ सहस्रबाहवे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसिद्धिप्रदायकाय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ वज्रनखाय नमः। ॐ महानन्दाय नमः। ॐ परन्तपाय नमः। ॐ सर्वमन्त्रैकरूपाय नमः। ॐ सर्वयन्त्रविदारणाय नमः। ॐ सर्वतन्त्रात्मकाय नमः। ॐ अव्यक्ताय नमः। ॐ सुव्यक्ताय नमः। ॐ भक्तवत्सलाय नमः। ॐ वैशाखशुक्लभूतोत्थाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ उदारकीर्तये नमः। ॐ पुण्यात्मने नमः। ॐ महात्मने नमः। ॐ चण्डविक्रमाय नमः। ॐ वेदत्रयप्रपूज्याय नमः। ॐ भगवते नमः। ॐ परमेश्वराय नमः। ॐ श्रीवत्साङ्काय नमः। ॐ श्रीनिवासाय नमः। ॐ जगद्व्यापिने नमः। ॐ जगन्मयाय नमः। ॐ जगत्पालाय नमः। ॐ जगन्नाथाय नमः। ॐ महाकायाय नमः। ॐ द्विरूपभृते नमः। ॐ परमात्मने नमः। ॐ परस्मै ज्योतिषे नमः। ॐ निर्गुणाय नमः। ॐ नृकेसरिणे नमः। ॐ परतत्त्वाय नमः। ॐ परस्मै धाम्ने नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ लक्ष्मीनृसिंहाय नमः। ॐ सर्वात्मने नमः। ॐ धीराय नमः। ॐ प्रह्लादपालकाय नमः। ॐ नारसिंहाय नमः। ॐ महासिंहाय नमः। ॐ दिव्यसिंहाय नमः। ॐ महाबलाय नमः। ॐ उग्रसिंहाय नमः। ॐ महादेवाय नमः। ॐ स्तम्भजाय नमः। ॐ उग्रलोचनाय नमः। ॐ रौद्राय नमः। ॐ सर्वाद्भुताय नमः। ॐ श्रीमते नमः। ॐ योगानन्दाय नमः। ॐ त्रिविक्रमाय नमः। ॐ हरये नमः। ॐ कोलाहलाय नमः। ॐ चक्रिणे नमः। ॐ विजयाय नमः। ॐ जयवर्धनाय नमः। ॐ पञ्चाननाय नमः। ॐ परस्मै ब्रह्मणे नमः। ॐ अघोराय नमः। ॐ घोरविक्रमाय नमः। ॐ ज्वलन्मुखाय नमः। ॐ ज्वालमालिने नमः। ॐ महाज्वालाय नमः। ॐ महाप्रभवे नमः। ॐ निटिलाक्षाय नमः। ॐ सहस्राक्षाय नमः। ॐ दुर्निरीक्ष्याय नमः। ॐ प्रतापनाय नमः। ॐ महादंष्ट्रायुधाय नमः। ॐ प्राज्ञाय नमः। ॐ चण्डकोपिने नमः। ॐ सदाशिवाय नमः। ॐ हिरण्यकशिपुध्वंसिने नमः। ॐ दैत्यदानवभञ्जनाय नमः। ॐ गुडभद्राय नमः। ॐ महाभद्राय नमः। ॐ बलभद्राय नमः। ॐ सुभद्रकाय नमः। ॐ करालाय नमः। ॐ विकरालाय नमः। ॐ विकर्त्रे नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ त्रिलोकात्मने नमः। ॐ ईशाय नमः। ॐ सर्वेश्वराय नमः। ॐ विभवे नमः। ॐ भैरवाडम्बराय नमः। ॐ दिव्याय नमः। ॐ अच्युताय नमः। ॐ कविमाधवाय नमः। ॐ अधोक्षजाय नमः। ॐ अक्षराय नमः। ॐ शर्वाय नमः। ॐ वनमालिने नमः। ॐ वरप्रदाय नमः। ॐ विश्वम्भराय नमः। ॐ अद्भुताय नमः। ॐ भव्याय नमः। ॐ श्रीविष्णवे नमः। ॐ पुरुषोत्तमाय नमः। ॐ अनघास्राय नमः। ॐ नखास्राय नमः। ॐ सूर्यज्योतिषे नमः। ॐ सुरेश्वराय नमः। ॐ सहस्रबाहवे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसिद्धिप्रदायकाय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ वज्रनखाय नमः। ॐ महानन्दाय नमः। ॐ परन्तपाय नमः। ॐ सर्वमन्त्रैकरूपाय नमः। ॐ सर्वयन्त्रविदारणाय नमः। ॐ सर्वतन्त्रात्मकाय नमः। ॐ अव्यक्ताय नमः। ॐ सुव्यक्ताय नमः। ॐ भक्तवत्सलाय नमः। ॐ वैशाखशुक्लभूतोत्थाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ उदारकीर्तये नमः। ॐ पुण्यात्मने नमः। ॐ महात्मने नमः। ॐ चण्डविक्रमाय नमः। ॐ वेदत्रयप्रपूज्याय नमः। ॐ भगवते नमः। ॐ परमेश्वराय नमः। ॐ श्रीवत्साङ्काय नमः। ॐ श्रीनिवासाय नमः। ॐ जगद्व्यापिने नमः। ॐ जगन्मयाय नमः। ॐ जगत्पालाय नमः। ॐ जगन्नाथाय नमः। ॐ महाकायाय नमः। ॐ द्विरूपभृते नमः। ॐ परमात्मने नमः। ॐ परस्मै ज्योतिषे नमः। ॐ निर्गुणाय नमः। ॐ नृकेसरिणे नमः। ॐ परतत्त्वाय नमः। ॐ परस्मै धाम्ने नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ लक्ष्मीनृसिंहाय नमः। ॐ सर्वात्मने नमः। ॐ धीराय नमः। ॐ प्रह्लादपालकाय नमः। ॐ नारसिंहाय नमः। ॐ महासिंहाय नमः। ॐ दिव्यसिंहाय नमः। ॐ महाबलाय नमः। ॐ उग्रसिंहाय नमः। ॐ महादेवाय नमः। ॐ स्तम्भजाय नमः। ॐ उग्रलोचनाय नमः। ॐ रौद्राय नमः। ॐ सर्वाद्भुताय नमः। ॐ श्रीमते नमः। ॐ योगानन्दाय नमः। ॐ त्रिविक्रमाय नमः। ॐ हरये नमः। ॐ कोलाहलाय नमः। ॐ चक्रिणे नमः। ॐ विजयाय नमः। ॐ जयवर्धनाय नमः। ॐ पञ्चाननाय नमः। ॐ परस्मै ब्रह्मणे नमः। ॐ अघोराय नमः। ॐ घोरविक्रमाय नमः। ॐ ज्वलन्मुखाय नमः। ॐ ज्वालमालिने नमः। ॐ महाज्वालाय नमः। ॐ महाप्रभवे नमः। ॐ निटिलाक्षाय नमः। ॐ सहस्राक्षाय नमः। ॐ दुर्निरीक्ष्याय नमः। ॐ प्रतापनाय नमः। ॐ महादंष्ट्रायुधाय नमः। ॐ प्राज्ञाय नमः। ॐ चण्डकोपिने नमः। ॐ सदाशिवाय नमः। ॐ हिरण्यकशिपुध्वंसिने नमः। ॐ दैत्यदानवभञ्जनाय नमः। ॐ गुडभद्राय नमः। ॐ महाभद्राय नमः। ॐ बलभद्राय नमः। ॐ सुभद्रकाय नमः। ॐ करालाय नमः। ॐ विकरालाय नमः। ॐ विकर्त्रे नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ त्रिलोकात्मने नमः। ॐ ईशाय नमः। ॐ सर्वेश्वराय नमः। ॐ विभवे नमः। ॐ भैरवाडम्बराय नमः। ॐ दिव्याय नमः। ॐ अच्युताय नमः। ॐ कविमाधवाय नमः। ॐ अधोक्षजाय नमः। ॐ अक्षराय नमः। ॐ शर्वाय नमः। ॐ वनमालिने नमः। ॐ वरप्रदाय नमः। ॐ विश्वम्भराय नमः। ॐ अद्भुताय नमः। ॐ भव्याय नमः। ॐ श्रीविष्णवे नमः। ॐ पुरुषोत्तमाय नमः। ॐ अनघास्राय नमः। ॐ नखास्राय नमः। ॐ सूर्यज्योतिषे नमः। ॐ सुरेश्वराय नमः। ॐ सहस्रबाहवे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसिद्धिप्रदायकाय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ वज्रनखाय नमः। ॐ महानन्दाय नमः। ॐ परन्तपाय नमः। ॐ सर्वमन्त्रैकरूपाय नमः। ॐ सर्वयन्त्रविदारणाय नमः। ॐ सर्वतन्त्रात्मकाय नमः। ॐ अव्यक्ताय नमः। ॐ सुव्यक्ताय नमः। ॐ भक्तवत्सलाय नमः। ॐ वैशाखशुक्लभूतोत्थाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ उदारकीर्तये नमः। ॐ पुण्यात्मने नमः। ॐ महात्मने नमः। ॐ चण्डविक्रमाय नमः। ॐ वेदत्रयप्रपूज्याय नमः। ॐ भगवते नमः। ॐ परमेश्वराय नमः। ॐ श्रीवत्साङ्काय नमः। ॐ श्रीनिवासाय नमः। ॐ जगद्व्यापिने नमः। ॐ जगन्मयाय नमः। ॐ जगत्पालाय नमः। ॐ जगन्नाथाय नमः। ॐ महाकायाय नमः। ॐ द्विरूपभृते नमः। ॐ परमात्मने नमः। ॐ परस्मै ज्योतिषे नमः। ॐ निर्गुणाय नमः। ॐ नृकेसरिणे नमः। ॐ परतत्त्वाय नमः। ॐ परस्मै धाम्ने नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ लक्ष्मीनृसिंहाय नमः। ॐ सर्वात्मने नमः। ॐ धीराय नमः। ॐ प्रह्लादपालकाय नमः। ॐ नारसिंहाय नमः। ॐ महासिंहाय नमः। ॐ दिव्यसिंहाय नमः। ॐ महाबलाय नमः। ॐ उग्रसिंहाय नमः। ॐ महादेवाय नमः। ॐ स्तम्भजाय नमः। ॐ उग्रलोचनाय नमः। ॐ रौद्राय नमः। ॐ सर्वाद्भुताय नमः। ॐ श्रीमते नमः। ॐ योगानन्दाय नमः। ॐ त्रिविक्रमाय नमः। ॐ हरये नमः। ॐ कोलाहलाय नमः। ॐ चक्रिणे नमः। ॐ विजयाय नमः। ॐ जयवर्धनाय नमः। ॐ पञ्चाननाय नमः। ॐ परस्मै ब्रह्मणे नमः। ॐ अघोराय नमः। ॐ घोरविक्रमाय नमः। ॐ ज्वलन्मुखाय नमः। ॐ ज्वालमालिने नमः। ॐ महाज्वालाय नमः। ॐ महाप्रभवे नमः। ॐ निटिलाक्षाय नमः। ॐ सहस्राक्षाय नमः। ॐ दुर्निरीक्ष्याय नमः। ॐ प्रतापनाय नमः। ॐ महादंष्ट्रायुधाय नमः। ॐ प्राज्ञाय नमः। ॐ चण्डकोपिने नमः। ॐ सदाशिवाय नमः। ॐ हिरण्यकशिपुध्वंसिने नमः। ॐ दैत्यदानवभञ्जनाय नमः। ॐ गुडभद्राय नमः। ॐ महाभद्राय नमः। ॐ बलभद्राय नमः। ॐ सुभद्रकाय नमः। ॐ करालाय नमः। ॐ विकरालाय नमः। ॐ विकर्त्रे नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ त्रिलोकात्मने नमः। ॐ ईशाय नमः। ॐ सर्वेश्वराय नमः। ॐ विभवे नमः। ॐ भैरवाडम्बराय नमः। ॐ दिव्याय नमः। ॐ अच्युताय नमः। ॐ कविमाधवाय नमः। ॐ अधोक्षजाय नमः। ॐ अक्षराय नमः। ॐ शर्वाय नमः। ॐ वनमालिने नमः। ॐ वरप्रदाय नमः। ॐ विश्वम्भराय नमः। ॐ अद्भुताय नमः। ॐ भव्याय नमः। ॐ श्रीविष्णवे नमः। ॐ पुरुषोत्तमाय नमः। ॐ अनघास्राय नमः। ॐ नखास्राय नमः। ॐ सूर्यज्योतिषे नमः। ॐ सुरेश्वराय नमः। ॐ सहस्रबाहवे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसिद्धिप्रदायकाय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ वज्रनखाय नमः। ॐ महानन्दाय नमः। ॐ परन्तपाय नमः। ॐ सर्वमन्त्रैकरूपाय नमः। ॐ सर्वयन्त्रविदारणाय नमः। ॐ सर्वतन्त्रात्मकाय नमः। ॐ अव्यक्ताय नमः। ॐ सुव्यक्ताय नमः। ॐ भक्तवत्सलाय नमः। ॐ वैशाखशुक्लभूतोत्थाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ उदारकीर्तये नमः। ॐ पुण्यात्मने नमः। ॐ महात्मने नमः। ॐ चण्डविक्रमाय नमः। ॐ वेदत्रयप्रपूज्याय नमः। ॐ भगवते नमः। ॐ परमेश्वराय नमः। ॐ श्रीवत्साङ्काय नमः। ॐ श्रीनिवासाय नमः। ॐ जगद्व्यापिने नमः। ॐ जगन्मयाय नमः। ॐ जगत्पालाय नमः। ॐ जगन्नाथाय नमः। ॐ महाकायाय नमः। ॐ द्विरूपभृते नमः। ॐ परमात्मने नमः। ॐ परस्मै ज्योतिषे नमः। ॐ निर्गुणाय नमः। ॐ नृकेसरिणे नमः। ॐ परतत्त्वाय नमः। ॐ परस्मै धाम्ने नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ लक्ष्मीनृसिंहाय नमः। ॐ सर्वात्मने नमः। ॐ धीराय नमः। ॐ प्रह्लादपालकाय नमः। ॐ नारसिंहाय नमः। ॐ महासिंहाय नमः। ॐ दिव्यसिंहाय नमः। ॐ महाबलाय नमः। ॐ उग्रसिंहाय नमः। ॐ महादेवाय नमः। ॐ स्तम्भजाय नमः। ॐ उग्रलोचनाय नमः। ॐ रौद्राय नमः। ॐ सर्वाद्भुताय नमः। ॐ श्रीमते नमः। ॐ योगानन्दाय नमः। ॐ त्रिविक्रमाय नमः। ॐ हरये नमः। ॐ कोलाहलाय नमः। ॐ चक्रिणे नमः। ॐ विजयाय नमः। ॐ जयवर्धनाय नमः। ॐ पञ्चाननाय नमः। ॐ परस्मै ब्रह्मणे नमः। ॐ अघोराय नमः। ॐ घोरविक्रमाय नमः। ॐ ज्वलन्मुखाय नमः। ॐ ज्वालमालिने नमः। ॐ महाज्वालाय नमः। ॐ महाप्रभवे नमः। ॐ निटिलाक्षाय नमः। ॐ सहस्राक्षाय नमः। ॐ दुर्निरीक्ष्याय नमः। ॐ प्रतापनाय नमः। ॐ महादंष्ट्रायुधाय नमः। ॐ प्राज्ञाय नमः। ॐ चण्डकोपिने नमः। ॐ सदाशिवाय नमः। ॐ हिरण्यकशिपुध्वंसिने नमः। ॐ दैत्यदानवभञ्जनाय नमः। ॐ गुडभद्राय नमः। ॐ महाभद्राय नमः। ॐ बलभद्राय नमः। ॐ सुभद्रकाय नमः। ॐ करालाय नमः। ॐ विकरालाय नमः। ॐ विकर्त्रे नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ त्रिलोकात्मने नमः। ॐ ईशाय नमः। ॐ सर्वेश्वराय नमः। ॐ विभवे नमः। ॐ भैरवाडम्बराय नमः। ॐ दिव्याय नमः। ॐ अच्युताय नमः। ॐ कविमाधवाय नमः। ॐ अधोक्षजाय नमः। ॐ अक्षराय नमः। ॐ शर्वाय नमः। ॐ वनमालिने नमः। ॐ वरप्रदाय नमः। ॐ विश्वम्भराय नमः। ॐ अद्भुताय नमः। ॐ भव्याय नमः। ॐ श्रीविष्णवे नमः। ॐ पुरुषोत्तमाय नमः। ॐ अनघास्राय नमः। ॐ नखास्राय नमः। ॐ सूर्यज्योतिषे नमः। ॐ सुरेश्वराय नमः। ॐ सहस्रबाहवे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसिद्धिप्रदायकाय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ वज्रनखाय नमः। ॐ महानन्दाय नमः। ॐ परन्तपाय नमः। ॐ सर्वमन्त्रैकरूपाय नमः। ॐ सर्वयन्त्रविदारणाय नमः। ॐ सर्वतन्त्रात्मकाय नमः। ॐ अव्यक्ताय नमः। ॐ सुव्यक्ताय नमः। ॐ भक्तवत्सलाय नमः। ॐ वैशाखशुक्लभूतोत्थाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ उदारकीर्तये नमः। ॐ पुण्यात्मने नमः। ॐ महात्मने नमः। ॐ चण्डविक्रमाय नमः। ॐ वेदत्रयप्रपूज्याय नमः। ॐ भगवते नमः। ॐ परमेश्वराय नमः। ॐ श्रीवत्साङ्काय नमः। ॐ श्रीनिवासाय नमः। ॐ जगद्व्यापिने नमः। ॐ जगन्मयाय नमः। ॐ जगत्पालाय नमः। ॐ जगन्नाथाय नमः। ॐ महाकायाय नमः। ॐ द्विरूपभृते नमः। ॐ परमात्मने नमः। ॐ परस्मै ज्योतिषे नमः। ॐ निर्गुणाय नमः। ॐ नृकेसरिणे नमः। ॐ परतत्त्वाय नमः। ॐ परस्मै धाम्ने नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ लक्ष्मीनृसिंहाय नमः। ॐ सर्वात्मने नमः। ॐ धीराय नमः। ॐ प्रह्लादपालकाय नमः। ॐ नारसिंहाय नमः। ॐ महासिंहाय नमः। ॐ दिव्यसिंहाय नमः। ॐ महाबलाय नमः। ॐ उग्रसिंहाय नमः। ॐ महादेवाय नमः। ॐ स्तम्भजाय नमः। ॐ उग्रलोचनाय नमः। ॐ रौद्राय नमः। ॐ सर्वाद्भुताय नमः। ॐ श्रीमते नमः। ॐ योगानन्दाय नमः। ॐ त्रिविक्रमाय नमः। ॐ हरये नमः। ॐ कोलाहलाय नमः। ॐ चक्रिणे नमः। ॐ विजयाय नमः। ॐ जयवर्धनाय नमः। ॐ पञ्चाननाय नमः। ॐ परस्मै ब्रह्मणे नमः। ॐ अघोराय नमः। ॐ घोरविक्रमाय नमः। ॐ ज्वलन्मुखाय नमः। ॐ ज्वालमालिने नमः। ॐ महाज्वालाय नमः। ॐ महाप्रभवे नमः। ॐ निटिलाक्षाय नमः। ॐ सहस्राक्षाय नमः। ॐ दुर्निरीक्ष्याय नमः। ॐ प्रतापनाय नमः। ॐ महादंष्ट्रायुधाय नमः। ॐ प्राज्ञाय नमः। ॐ चण्डकोपिने नमः। ॐ सदाशिवाय नमः। ॐ हिरण्यकशिपुध्वंसिने नमः। ॐ दैत्यदानवभञ्जनाय नमः। ॐ गुडभद्राय नमः। ॐ महाभद्राय नमः। ॐ बलभद्राय नमः। ॐ सुभद्रकाय नमः। ॐ करालाय नमः। ॐ विकरालाय नमः। ॐ विकर्त्रे नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ त्रिलोकात्मने नमः। ॐ ईशाय नमः। ॐ सर्वेश्वराय नमः। ॐ विभवे नमः। ॐ भैरवाडम्बराय नमः। ॐ दिव्याय नमः। ॐ अच्युताय नमः। ॐ कविमाधवाय नमः। ॐ अधोक्षजाय नमः। ॐ अक्षराय नमः। ॐ शर्वाय नमः। ॐ वनमालिने नमः। ॐ वरप्रदाय नमः। ॐ विश्वम्भराय नमः। ॐ अद्भुताय नमः। ॐ भव्याय नमः। ॐ श्रीविष्णवे नमः। ॐ पुरुषोत्तमाय नमः। ॐ अनघास्राय नमः। ॐ नखास्राय नमः। ॐ सूर्यज्योतिषे नमः। ॐ सुरेश्वराय नमः। ॐ सहस्रबाहवे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसिद्धिप्रदायकाय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ वज्रनखाय नमः। ॐ महानन्दाय नमः। ॐ परन्तपाय नमः। ॐ सर्वमन्त्रैकरूपाय नमः। ॐ सर्वयन्त्रविदारणाय नमः। ॐ सर्वतन्त्रात्मकाय नमः। ॐ अव्यक्ताय नमः। ॐ सुव्यक्ताय नमः। ॐ भक्तवत्सलाय नमः। ॐ वैशाखशुक्लभूतोत्थाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ उदारकीर्तये नमः। ॐ पुण्यात्मने नमः। ॐ महात्मने नमः। ॐ चण्डविक्रमाय नमः। ॐ वेदत्रयप्रपूज्याय नमः। ॐ भगवते नमः। ॐ परमेश्वराय नमः। ॐ श्रीवत्साङ्काय नमः। ॐ श्रीनिवासाय नमः। ॐ जगद्व्यापिने नमः। ॐ जगन्मयाय नमः। ॐ जगत्पालाय नमः। ॐ जगन्नाथाय नमः। ॐ महाकायाय नमः। ॐ द्विरूपभृते नमः। ॐ परमात्मने नमः। ॐ परस्मै ज्योतिषे नमः। ॐ निर्गुणाय नमः। ॐ नृकेसरिणे नमः। ॐ परतत्त्वाय नमः। ॐ परस्मै धाम्ने नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ लक्ष्मीनृसिंहाय नमः। ॐ सर्वात्मने नमः। ॐ धीराय नमः। ॐ प्रह्लादपालकाय नमः। ॐ नारसिंहाय नमः। ॐ महासिंहाय नमः। ॐ दिव्यसिंहाय नमः। ॐ महाबलाय नमः। ॐ उग्रसिंहाय नमः। ॐ महादेवाय नमः। ॐ स्तम्भजाय नमः। ॐ उग्रलोचनाय नमः। ॐ रौद्राय नमः। ॐ सर्वाद्भुताय नमः। ॐ श्रीमते नमः। ॐ योगानन्दाय नमः। ॐ त्रिविक्रमाय नमः। ॐ हरये नमः। ॐ कोलाहलाय नमः। ॐ चक्रिणे नमः। ॐ विजयाय नमः। ॐ जयवर्धनाय नमः। ॐ पञ्चाननाय नमः। ॐ परस्मै ब्रह्मणे नमः। ॐ अघोराय नमः। ॐ घोरविक्रमाय नमः। ॐ ज्वलन्मुखाय नमः। ॐ ज्वालमालिने नमः। ॐ महाज्वालाय नमः। ॐ महाप्रभवे नमः। ॐ निटिलाक्षाय नमः। ॐ सहस्राक्षाय नमः। ॐ दुर्निरीक्ष्याय नमः। ॐ प्रतापनाय नमः। ॐ महादंष्ट्रायुधाय नमः। ॐ प्राज्ञाय नमः। ॐ चण्डकोपिने नमः। ॐ सदाशिवाय नमः। ॐ हिरण्यकशिपुध्वंसिने नमः। ॐ दैत्यदानवभञ्जनाय नमः। ॐ गुडभद्राय नमः। ॐ महाभद्राय नमः। ॐ बलभद्राय नमः। ॐ सुभद्रकाय नमः। ॐ करालाय नमः। ॐ विकरालाय नमः। ॐ विकर्त्रे नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ त्रिलोकात्मने नमः। ॐ ईशाय नमः। ॐ सर्वेश्वराय नमः। ॐ विभवे नमः। ॐ भैरवाडम्बराय नमः। ॐ दिव्याय नमः। ॐ अच्युताय नमः। ॐ कविमाधवाय नमः। ॐ अधोक्षजाय नमः। ॐ अक्षराय नमः। ॐ शर्वाय नमः। ॐ वनमालिने नमः। ॐ वरप्रदाय नमः। ॐ विश्वम्भराय नमः। ॐ अद्भुताय नमः। ॐ भव्याय नमः। ॐ श्रीविष्णवे नमः। ॐ पुरुषोत्तमाय नमः। ॐ अनघास्राय नमः। ॐ नखास्राय नमः। ॐ सूर्यज्योतिषे नमः। ॐ सुरेश्वराय नमः। ॐ सहस्रबाहवे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसिद्धिप्रदायकाय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ वज्रनखाय नमः। ॐ महानन्दाय नमः। ॐ परन्तपाय नमः। ॐ सर्वमन्त्रैकरूपाय नमः। ॐ सर्वयन्त्रविदारणाय नमः। ॐ सर्वतन्त्रात्मकाय नमः। ॐ अव्यक्ताय नमः। ॐ सुव्यक्ताय नमः। ॐ भक्तवत्सलाय नमः। ॐ वैशाखशुक्लभूतोत्थाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ उदारकीर्तये नमः। ॐ पुण्यात्मने नमः। ॐ महात्मने नमः। ॐ चण्डविक्रमाय नमः। ॐ वेदत्रयप्रपूज्याय नमः। ॐ भगवते नमः। ॐ परमेश्वराय नमः। ॐ श्रीवत्साङ्काय नमः। ॐ श्रीनिवासाय नमः। ॐ जगद्व्यापिने नमः। ॐ जगन्मयाय नमः। ॐ जगत्पालाय नमः। ॐ जगन्नाथाय नमः। ॐ महाकायाय नमः। ॐ द्विरूपभृते नमः। ॐ परमात्मने नमः। ॐ परस्मै ज्योतिषे नमः। ॐ निर्गुणाय नमः। ॐ नृकेसरिणे नमः। ॐ परतत्त्वाय नमः। ॐ परस्मै धाम्ने नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ लक्ष्मीनृसिंहाय नमः। ॐ सर्वात्मने नमः। ॐ धीराय नमः। ॐ प्रह्लादपालकाय नमः। ॐ नारसिंहाय नमः। ॐ महासिंहाय नमः। ॐ दिव्यसिंहाय नमः। ॐ महाबलाय नमः। ॐ उग्रसिंहाय नमः। ॐ महादेवाय नमः। ॐ स्तम्भजाय नमः। ॐ उग्रलोचनाय नमः। ॐ रौद्राय नमः। ॐ सर्वाद्भुताय नमः। ॐ श्रीमते नमः। ॐ योगानन्दाय नमः। ॐ त्रिविक्रमाय नमः। ॐ हरये नमः। ॐ कोलाहलाय नमः। ॐ चक्रिणे नमः। ॐ विजयाय नमः। ॐ जयवर्धनाय नमः। ॐ पञ्चाननाय नमः। ॐ परस्मै ब्रह्मणे नमः। ॐ अघोराय नमः। ॐ घोरविक्रमाय नमः। ॐ ज्वलन्मुखाय नमः। ॐ ज्वालमालिने नमः। ॐ महाज्वालाय नमः। ॐ महाप्रभवे नमः। ॐ निटिलाक्षाय नमः। ॐ सहस्राक्षाय नमः। ॐ दुर्निरीक्ष्याय नमः। ॐ प्रतापनाय नमः। ॐ महादंष्ट्रायुधाय नमः। ॐ प्राज्ञाय नमः। ॐ चण्डकोपिने नमः। ॐ सदाशिवाय नमः। ॐ हिरण्यकशिपुध्वंसिने नमः। ॐ दैत्यदानवभञ्जनाय नमः। ॐ गुडभद्राय नमः। ॐ महाभद्राय नमः। ॐ बलभद्राय नमः। ॐ सुभद्रकाय नमः। ॐ करालाय नमः। ॐ विकरालाय नमः। ॐ विकर्त्रे नमः। ॐ सर्वकर्तृकाय नमः। ॐ शिंशुमाराय नमः। ॐ त्रिलोकात्मने नमः। ॐ ईशाय नमः। ॐ सर्वेश्वराय नमः। ॐ विभवे नमः। ॐ भैरवाडम्बराय नमः। ॐ दिव्याय नमः। ॐ अच्युताय नमः। ॐ कविमाधवाय नमः। ॐ अधोक्षजाय नमः। ॐ अक्षराय नमः। ॐ शर्वाय नमः। ॐ वनमालिने नमः। ॐ वरप्रदाय नमः। ॐ विश्वम्भराय नमः। ॐ अद्भुताय नमः। ॐ भव्याय नमः। ॐ श्रीविष्णवे नमः। ॐ पुरुषोत्तमाय नमः। ॐ अनघास्राय नमः। ॐ नखास्राय नमः। ॐ सूर्यज्योतिषे नमः। ॐ सुरेश्वराय नमः। ॐ सहस्रबाहवे नमः। ॐ सर्वज्ञाय नमः। ॐ सर्वसिद्धिप्रदायकाय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ वज्रनखाय नमः। ॐ महानन्दाय नमः। ॐ परन्तपाय नमः। ॐ सर्वमन्त्रैकरूपाय नमः। ॐ सर्वयन्त्रविदारणाय नमः। ॐ सर्वतन्त्रात्मकाय नमः। ॐ अव्यक्ताय नमः। ॐ सुव्यक्ताय नमः। ॐ भक्तवत्सलाय नमः। ॐ वैशाखशुक्लभूतोत्थाय नमः। ॐ शरणागतवत्सलाय नमः। ॐ उदारकीर्तये नमः। ॐ पुण्यात्मने नमः। ॐ महात्मने नमः। ॐ चण्डविक्रमाय नमः। ॐ वेदत्रयप्रपूज्याय नमः। ॐ भगवते नमः। ॐ परमेश्वराय नमः। ॐ श्रीवत्साङ्काय नमः। ॐ श्रीनिवासाय नमः। ॐ जगद्व्यापिने नमः। ॐ जगन्मयाय नमः। ॐ जगत्पालाय नमः। ॐ जगन्नाथाय नमः। ॐ महाकायाय नमः। ॐ द्विरूपभृते नमः। ॐ परमात्मने नमः। ॐ परस्मै ज्योतिषे नमः। ॐ निर्गुणाय नमः। ॐ नृकेसरिणे नमः। ॐ परतत्त्वाय नमः। ॐ परस्मै धाम्ने नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ लक्ष्मीनृसिंहाय नमः। ॐ सर्वात्मने नमः। ॐ धीराय नमः। ॐ प्रह्लादपालकाय नमः। इति श्रीनृसिंहाष्टोत्तरशतनामावलिः सम्पूर्णम्।